संकटनाशन गणेश स्तोत्र। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्त्या व्यासं शृणुन्नित्याम् आयुर्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गक्ष्यं गजभक्तं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत् गणपतिस्तोत्रं षडभिमाशवै फलं भवेत् संवत्सरेण सिद्धिं च लभते नक्त संशयाः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्रीनारदपुराणे संकटनाशन गणेशस्तोत्रं सम्पूर्णम्। संकटनाशन गणेशस्तोत्रम्। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्त्या व्यासं स्मरेत् नित्यम् आयुष्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गक्ष्यं गजभक्तं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजश्च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत् गणपतिस्तोत्रं षडभिर्माशै फलं भवेत् संवत्सरेण सिद्धिं च लभते नक्त संशयाः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यो समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति नारदपुराणे संकटनाशन गणेशस्तोत्रं सम्पूर्णम्। सूर्याष्टकम्। आदिदेव नमस्तेभ्यं प्रसीद मम भास्कर दिवाकर नमस्तेभ्यं प्रभाकर नमस्तुते। सप्तशं समारूढं प्रचण्डं कश्यपत्मजां श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं। ललितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। त्रिगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरान् महापापहरं देवं